उत्तिष्ठोत्तिष्ठ सामीरि पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ हरिशार्दूलं कर्तव्यं भक्तपालनम्। उत्तिष्ठोत्तिष्ठ कीशेष उत्तिष्ठ विजयध्वज। उत्तिष्ठ हनुमान् वीर त्रैलोक्यं मङ्गलं कुरु। श्रीरामनाम जपसीधुरसप्रमोद सीतामनोहर पदाम्बुजभक्तियुक्ता। श्रीरामकार्यसफलीकृतकीर्तिसान्द्रा श्रीरामदूत हनुमान् तव सुप्रभातम्। उत्तिष्ठ कीशपतिरुग्मरुचिप्रदीप्ता उत्तिष्ठ केसरि तनूज महोरुतेजा। उत्तिष्ठ भक्तजनपालनकाङ्क्षितात्मन् श्रीरामदूत हनुमान् तव सुप्रभातम्। श्रीकण्ठवीर्यजनिताद्भुतदेवमौळे ओङ्काररूपमहितोन्नतरूपशीला। षड्वीजवर्णललितामलदिव्यकीर्ते श्रीरामदूत हनुमान् तव सुप्रभातम्। क्रोडाश्ववानर मृगेन्द्र खगेन्द्र कण्ठा पञ्चास्वभासघनशाश्वतदेवदेवा। पिङ्गाक्षवीणकृपामृतवारिराशे श्रीरामदूत हनुमान् तव सुप्रभातम्। रक्तपिशाच भयभूतमहार्तिनाशा विद्यायुरैश्वर्यबलारिशयप्रदाता। प्रत्यक्षदेव नरकामितपारिजाता श्रीरामदूत हनुमान् तव सुप्रभातम्। श्रीललिताञ्जलिसमुद्भवरत्नदीपा कीशेषकेसरि महोदयपुत्ररत्ना। वायुर्वरात्मज महर्षिसुरासिसेव्या श्रीरामदूत हनुमान् तव सुप्रभातम्। सपार्श्वशिष्य सकलान्तरवेदवेद्या सुग्रीवमित्रदशकण्ठमदावहर्ताः। सौमित्रजीवितसिताम्बुजपूर्णसोमा श्रीरामदूत हनुमान् तव सुप्रभातम्। उल्लङ्घ्य सिन्धुशिलिम्पममानतुल्यं सीतापति विपुलशोकनिवारणाद्यं। विश्वासकल्पितसमर्पितज्ञानमुद्रा श्रीरामदूत हनुमान् तव सुप्रभातम्। भक्तार्तिदूरदुरितौषु निवारणाढ्या मोक्षप्रदायक सुमन्त्रसुदीव्यमाना। विश्वासभक्तजनवेष्टितगेहदीपा श्रीरामदूत हनुमान् तव सुप्रभातम्। मौलीन्द्रदिव्यगणवेष्टितसन्निधाना बिल्वप्रसूनसमलङ्कीतपादयुग्मा। अस्रिक्प्रणामसुमहसि स्वीकुरुष्व श्रीरामदूत हनुमान् तव सुप्रभातम्। नित्यं स्मरामि कपिनायकमार्तिदूरम् नित्यं स्मरामि रघुनाथपदारविन्दम्। नित्यं स्मरामि भवदीयमनोज्ञकीर्तिम् श्रीरामदूत हनुमान् तव सुप्रभातम्। सन्दीप्तिहेमनिभवर्णतनूविलासा बालार्कसन्निभमुखाम्बुजदिव्यभासा। मन्दारहारमणिहारसमञ्चिताङ्गा श्रीरामदूत हनुमान् तव सुप्रभातम्। श्रीस्पारबिन्दुनिपीडीकृतनीरजाताः तत्तुल्यमानितसुलोचनदृष्टिसौम्याः। अस्मिन्न तेन कृपया पवमानसूनु श्रीरामदूत हनुमान् तव सुप्रभातम्। सुप्रभातम्। अस्मत्कुटुम्बपरिपालनकाङ्क्षितात्मन् मां पाहि पाहि निरतं निजभक्तपोष। स्वीकार मां सदुपचारसुपूजनैश्च श्रीरामदूत हनुमान् तव सुप्रभातम्। उन्मील्य नेत्रयुगलं निजदासपोषम् निर्मूल्य भक्तजनदैन्यमयूखपालिम् सम्भाव्य मामकविचारविदूरकार्यम् श्रीरामदूत हनुमान् तव सुप्रभातम्। प्रातर्नमामि शरणागतरक्षणाङ्कम् दुर्वारशत्रुजनभीकरमूर्तिमन्तम् अस्मन्मनोकुमुदपूर्णशशाङ्करूपम् श्रीरामदूत हनुमान् तव सुप्रभातम्। ब्रह्मेन्द्रदिक्पतिसुरासि महर्षयास्ते ब्रह्मात्मसह सुभक्तमुनीन्द्रवर्या गेहान्तिकेति वहि पूजानवस्तुयुक्ता श्रीरामदूत हनुमान् तव सुप्रभातम्। ह्रीङ्काररूप अरुणानन विश्वरूपा प्रत्यूषवाज्ञनिनदै शृणु मन्दिरातम् शीघ्रं प्रसीद सुगुणाकर दीनबन्धो श्रीरामदूत हनुमान् तव सुप्रभातम्।